आगमार्थन्तु देवानाम् गमनार्थन्तु रक्षसाम् कुर्वे घण्टारवम् तत्र देवताह्वानलाञ्छनम्। कलशपूजा। कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः। कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽपि अथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बु समाश्रिताः। आयान्तु शिवपूजार्थम् दुरितक्षयकारकाः। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे।